नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्रयमानिलेभ्यः नमोस्तु चन्द्रार्कमरुद्गणेभ्यः जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौशलेन्द्रस्य रामस्याकृष्टकर्मणः हनूमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः यत्र यत्र रघुनाथ कीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकम् चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनं श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम। अद्य समुपस्थिताः अस्माकं शुभचिन्तकाः अत्यन्तं प्रियाः अन्तेवासिनः छात्राः अथ च समुपस्थिताः विद्वांसः आचार्याः सदाचारिणः महान्तः तपस्विनः एवञ्च संस्कृतशौर्यम् इति समूहस्य सञ्चालकाः अस्माकम् अत्यन्तं प्रेयांसः प्रियभाजः शिष्याः श्रीराजकुमारमहाभागाः यैः एतादृशं पारम्परिकशास्त्रसंरक्षणाय कार्यं सञ्चाल्यते तेषाम् अनुरोधेन वैयाकरणभूषणसारग्रन्थं व्याख्यातुम् अहमत्र समुपस्थितोऽस्मि। अतः ये मां पश्यन्ति अहं च इमान् पश्यामि तेषां सर्वेषां विदुषाम् अहं हृदयेन स्वागतं व्याहरामि स्वागतं च बिभर्मि। भवतां साहाय्यम् अत्यन्तमपेक्षितं वर्तते। भवतां साहाय्येन अयं कार्यक्रमः अत्र सञ्चाल्यते। यदि भवतां साहाय्यं न स्यात् तर्हि मन्येऽहं पारम्परिकशास्त्राणां व्याख्यानं सर्वथा निष्प्रयोजनं स्यात्। अतः यस्य कस्यापि पारम्परिकशास्त्रस्य प्रयोजनत्वं यद्यस्ति आयाति च तत्र भवतां साहाय्यम् एव तत्र कारणं विद्यते। अतः भवद्भ्यः सर्वेभ्यः धन्यवादमहं प्रेक्षामि यद् भवन्तः न केवलं मां पश्यन्ति अपितु अनुदिनम् आगत्य समयेन पारम्परिकशास्त्रसंरक्षणरूपकर्मणि भवन्तः प्रवृत्ताः भवन्ति। अतः भगवान् विश्वनाथः अत्यन्तं प्रसीदति। एवञ्च सर्वेभ्यः आशीर्वचांसि च तैः प्रदीयन्ते। महान् प्रकल्पः अस्ति यस्य प्रकल्पस्य सञ्चालनं सर्वैः क्रियते इति। अतः बारंबारं स्वागतम् अहं बिभर्मि आधमर्ण्यं च विज्ञापयामि। गतदिने किमप्यध्यापितमासीत् तत्र सर्वप्रथमं भूषणसारग्रन्थे तत्रापि धात्वर्थप्रकरणे कौण्डभट्टेन किमपि प्रतिज्ञातं किमपि संकल्पितं तत्र यद्यपि अन्येषां दार्शनिकानां मतमपि निराकरणीयं तेषां संकल्पः तथापि निराकरणात् पूर्वम् अस्माकं शाब्दिकानां धात्वर्थविषये कीदृशं मतं विद्यते तस्य मतस्यापि उपस्थापनम् अवश्यमस्माभिः करणीयमिति कृत्वा आदौ शाब्दिकसिद्धान्तम् उपस्थापयति कौण्डभट्टः। शाब्दिकानां के भवन्ति सिद्धान्ताः इति प्रश्ने तत्रादौ एव कौण्डभट्टः प्रतिजानीते फलव्यापारयोर्धातुः
इदम एकम वाक्यम वर्तते। फल व्यापारयोर्धातुः एतस्मिन् वाक्ये महान् विचारः तैः कृतः। कारिकार्थ विचारानन्तरं फलस्य स्वरूपं कीदृशं वर्तते, तत्रापि व्यापारस्य स्वरूपं कीदृशं वर्तते, तत्रापि कृदन्तेन शब्देन या क्रिया प्रतिपाद्यते तत्र सिद्धत्वं कथमस्ति, धातुना च या यो हि व्यापारः प्रतिपाद्यते तत्र साध्यत्वं कथमागच्छति, तत्रापि सिद्धत्वं साध्यत्वं च किमस्ति। एतत् सर्वं महता समारंभेण संकल्पितं निरूपितं च ग्रन्थेन कौण्डभट्टेन। तस्मात् धात्वर्थं निरूप्य फल व्यापारयोः धातुवाच्यत्वमिति निरूप्य इदानीम् आश्रये तु तिङ्स्मृताः इति वाक्येन धातुत्वर यः तिङ् प्रत्ययः तस्य अर्थं निरूपयितुम् उपक्रमते कौण्डभट्टः। तत्र धात्वर्थं निरूप्य धातुत्तर जायमानः कश्चित् प्रत्ययः तिङ् प्रत्ययः, तस्य तिङ् प्रत्ययस्य अर्थः कः इत्यपि अंगत्वेन निरूपणीयं वर्तते। अंगी धात्वर्थः समग्रेपि धात्वर्थ प्रकरणे अंगी धात्वर्थः विद्यते। तत्र अंगत्वेन तिङर्थ निरूपणमप्यावश्यकम्। न हि अंगमन्तरा अंगिनं तावत् अंगित्वेन प्रसिद्धं भवति, अंगित्वेन तस्य व्यवहारः केनापि कर्तुं शक्यः। अतः अवश्यम् अंगिना सह अंगस्यापि निरूपणम् आवश्यकमिति कृत्वा कौण्डभट्टः इदानीं धात्वर्थ निरूपणे यद् यद् अंगं वर्तते तस्यापि निरूपणं करोतीति। तत्र अतएव उच्यते आश्रये तु तिङ्स्मृताः, तिङर्थं निरूपयति। आश्रये तु तिङ्स्मृताः इत्यत्र कस्य आश्रयः, आश्रयः कस्य इत्यपि तावत् जिज्ञासा भवति। यतो हि आश्रयः क्वचित् कर्तृकर्म द्वारा क्रियायाः अपि आश्रयः प्राप्यते। साश्रयः अत्र विवक्षितः न वा, क्वचित् फलस्यापि आश्रयः प्राप्यते, क्वचित् व्यापारस्य आश्रयः प्राप्यते। तत्र आश्रयपदेन किं ग्राह्यम्, कस्य आश्रयः, अस्य आश्रयस्य निरूपकः कः, आश्रये या आश्रयता वर्तते तस्याः निरूपकः कः वर्तते। यतो हि निरूपकभेदेनैव आश्रयता आश्रयस्य च भिन्नत्वं प्रतिपाद्यते। तत्र आश्रये तु तिङ्स्मृताः इति वाक्ये सर्वप्रथमम् आश्रयः आश्रयत्वेन निरूप्यः। आश्रयत्वम् अखण्डोपाधिः, न तावद् आश्रयत्वं जातिः। यथा आकाशत्वम् अखण्डोपाधिः न जातिः, तद्वदेव अत्रापि आश्रये यद् आश्रयता अस्ति, आश्रये यच्च आश्रयत्वं वर्तते तच्च आश्रयत्वं सर्वथा अखण्डोपाधिः। तत्र स्वरूपेण भासमानः धर्मः, यह धर्मः स्वरूपतः भासते यस्मिन् द्रव्ये स एव धर्मः अखण्डोपाधि शब्देन अत्र ग्राह्यः। आश्रयत्वं न हि समवायेन भासते, आश्रयत्वम् आश्रये स्वरूपेण भासते। अतः स्वरूप संबंधेन स्वरूपेण वा स्वरूपतः भासमानः कश्चित् धर्मविशेषः एव आश्रयत्वं स च अखण्डोपाधिः। तत्र आश्रय इत्यस्य व्याख्यानं करोति कौण्डभट्टः। आश्रय इत्यस्य अर्थः फलाश्रय, व्यापाराश्रय। तस्मात्
तिङ् पदस्य शक्तिः क्वचित् फलाश्रये वर्तते, क्वचित् व्यापाराश्रये वर्तते। फलाश्रयः इत्यस्य कः अभिप्रायः, व्यापाराश्रयः इत्यस्य अन्यत् तात्पर्यं किमस्ति? यतोहि यदि तिङ् पदस्य शक्तिः फलाश्रये व्यापाराश्रये च, तस्मात् तिङर्थः फलाश्रयः व्यापाराश्रयः। यस्यार्थस्य शक्तिः यत्र तया च शक्त्या उपस्थाप्यमानः स एव अर्थः तद्वाच्यः इति सिद्धान्तानुरोधेन तत्र तिङर्थः फलाश्रयः व्यापाराश्रयश्च। तर्हि व्यापाराश्रयः यदि तिङर्थः, फलाश्रयश्च यदि तिङर्थः, तदा फलाश्रयस्य पर्यायभूतः शब्दः कः अस्ति? तदा फलाश्रयस्य पर्यायभूतः शब्दः कर्मिति। फलाश्रयः इत्यस्य अर्थः कर्मिति। फलाश्रयपदेन कर्म गृह्यते। व्यापाराश्रयः इत्यस्य अभिप्रायः कर्ता इति। व्यापाराश्रयः कर्ता, फलाश्रयश्च कर्मिति। तस्मात् किं सिद्धम्? इदानीम् इदं सिद्धं यत् तिङर्थः क्वचित् कर्मो क्वचिच्च कर्ता इति। तर्हि तिङर्थः कर्म अस्ति, तिङर्थः व्यापाराश्रयः कर्ता इति। तर्हि तिङ्पदेन क्वचित् कर्ता आगच्छति, क्वचिच्च फलाश्रयभूतं कर्म आगच्छति। किन्तु सिद्धान्तः अस्ति अस्माकं सर्वेषां शाब्दिकानाम् अनन्यलभ्यो हि शब्दार्थः। अयं न्यायः वर्तते। अनन्यलभ्यो हि शब्दार्थः। न्यायस्य व्यवहारः बहुषु स्थलेषु विद्यते, बहुत्र विद्यते। केन अयं न्यायः आदौ प्रयुक्तः, कुतः अधिगतः अयं न्यायः? एतस्मिन् सन्दर्भे सर्वं तावत् इदानीं मौनम् अस्ति, न कोऽपि वक्ति। केवलम् इदमेव सर्वत्र लिख्यते, न्यायात् अनन्यलभ्यो हि शब्दार्थः इति न्यायात्। तर्हि अनन्यलभ्यो हि शब्दार्थः इति यः अन्यलभ्यो न भवति स एव अर्थः तस्य शब्दस्य अर्थः स एव यः अन्यलभ्यो न भवति। व्यापाराश्रयः तिङर्थः, फलाश्रयश्च तिङर्थः इति यदि अस्माभिः प्रतिपाद्यते, तदा फलं धातुलभ्यं, व्यापारश्च धातुलभ्यः। तस्मात् फलस्य व्यापारस्य अन्यलभ्यत्वेन सः तिङर्थः कथमपि भवितुं नार्हति। तस्मात् अवशिष्टः केवलम् आश्रयः। अयमाश्रयः न केनचित् लभ्यः, न वा धातुना, न वा अन्येन केनाप्युपायेन। तस्मात् अनन्यलभ्यो हि शब्दार्थः इति सिद्धान्तबलात् आश्रयस्तावत् तिङर्थः। स च आश्रयः पच्यते देवदत्तः देवदत्तेन ओदनः अत्रापि भाषते, देवदत्तः पचति अत्रापि भाषते। किन्तु तस्य आश्रयस्य निरूपकः निरूपकं भिन्नं भिन्नं वर्तते। क्वचित् फलेन निरूपितः अयम् आश्रयः, क्वचित् फलेन व्यापारेण च निरूपितः। तर्हि निरूपकस्य भेदेन तत्र आश्रयतापि भिन्ना, आश्रयत्वस्य भेदेन आश्रयोपि भिन्नः। शक्यतावच्छेदकस्य भेदेन शक्ये भेदः स्वीक्रियते। शक्यतावच्छेदकम् आश्रयत्वं यदि एकं, तदा सर्वोप्याश्रयः अपि एकः। किन्तु निरूपकभेदेन आश्रयता भिन्ना। यदि आश्रयत्वं स्वरूपेण भासमानः धर्मविशेषः यदस्ति आश्रयत्वं तद्भिन्नं, तर्हि शक्यतावच्छेदकस्य आश्रयत्वस्य निरूपकभेदेन भेदात् तदा आश्रयत्वस्य विशिष्टः यः आश्रयः सोऽपि भिन्नः इति रीत्या तत्र आश्रये एव शक्तिः, आश्रयः निरूपकभेदेन भिन्नः, अतः न कश्चन दोषः। अतएव कौण्डभट्टः कथयति
तत्र फलव्यापारयोः धातुलभ्यत्वात्। फलं धातुलभ्यं यतो हि फलव्यापारयोर्धातुः इति अस्माभिः प्रतिज्ञातम्। तस्मात् फलं धातुलभ्यं व्यापारोऽपि धातुलभ्यः अनन्यलभ्यो हि शब्दार्थः इति सिद्धान्तानुरोधेन न हि फलांशे तिङस्तिङ् पदस्य शक्तिः न वा व्यापारांशे आख्यातस्य शक्तिः। न हि आख्यातं फले शक्तं न वा आख्यातं व्यापारे शक्तं अपि कथम् अन्यलभ्यत्वात्। तस्मात् अनन्यलभ्यः शब्दार्थः इति सिद्धान्तानुरोधेन तत्र आश्रयमात्रं तत्र आख्यातस्य अर्थः। आश्रयमात्रं तिङर्थः। तत्र आश्रयः यदि तिङ् पदस्य शक्यः, यदि आश्रयः तिङ् आख्यातस्य शक्तिः आश्रये, तर्हि शक्यः शक्ति उपस्थाप्यः अर्थः आश्रयः। तस्माद् आश्रयः शक्यः। यदि शक्यः आश्रयः तर्हि आश्रयता शक्ये वर्तते। आश्रयता उच्छेदकं किमस्ति इति विचारयितुं प्रयतते कौण्डभट्टः। भवन्तः अपि विचारयन्तु। ग्रन्थे क्लेशः आश्रयः शक्ति उपस्थाप्य तिङ्निष्ठ शक्ति उपस्थाप्य आश्रयः। तस्मात् शक्ति उपस्थाप्यत्वेन आश्रयः शक्यः। शक्यता च आश्रये शक्यतावच्छेदकं च आश्रयत्वं तच्च आश्रयत्वं किम् इति विचारयितुम् इदानीं प्रभवति कौण्डभट्टः। अतः सः कथयति शक्यतावच्छेदकाश्रयत्वं तत्तत् शक्तिविशेषरूपम् इति कौण्डभट्टस्य इयं पंक्तिः। शक्यतावच्छेदकं यदाश्रयं तत्तद् शक्तिविशेषरूपम्। शक्तिविशेष इत्यस्य कोऽर्थः? धर्मविशेषः। शक्तिविशेषः आश्रयत्वं धर्मविशेषः। धर्मविशेषः इत्यस्य अर्थः इदम् आश्रयत्वं स्वरूपेण भासमानः कश्चित् शक्तिर्नाम धर्मः धर्मविशेषः। धर्मविशेषः इत्यस्यापि अभिप्रायः अखण्डोपाधिरूपः। आश्रयत्वम् अखण्डोपाधिः इति स्वयमेव कौण्डभट्टः अत्र निगदति यत् सुवर्त्यनिर्णये अस्माभिः प्रतिपादयिष्यते। यदा सुवर्त्यनिरूपणम् आगमिष्यति द्वितीया तृतीया सप्तमी विभक्तीनाम् आश्रयो अर्थः तन्निरूपणप्रसङ्गे आश्रयत्वं च किम्? तत्र उक्तम् आश्रयत्वं च अखण्डोपाधिः। तत्र अखण्डोपाधिशब्देन आश्रयत्वस्य निरूपणम्। अत्र शक्तिविशेषः। शक्तिर्नाम अखण्डो धर्मः। अखण्ड धर्मविशेषः। उपाधिर्नाम धर्मः। स्वरूपेण भासमानः न हि समवायेन भासमानः। स्वरूपेण भासमानः धर्मविशेषः शक्तिविशेषः धर्मविशेषः आश्रयत्वम्। तच्च आश्रयत्वं निरूपकभेदेन भिन्नं तद्भेदेन आश्रयो विभिन्नः। यतो हि शक्यतावच्छेदकस्य भेदेन शक्ये भेदः शक्तिभेदेन शक्यतावच्छेदकभेदेन शक्तिभेदः। यदि शक्यतावच्छेदकस्य भेदः तदा शक्तौ भेदः। शक्तिभेदे शक्यतावच्छेदकस्य भेदः शक्यतावच्छेदकस्य भेदे शक्ये भेदः। तर्हि शक्यतावच्छेदकं निरूपकभेदेन भिन्नं वर्तते। अतः भिन्नं शक्यतावच्छेदकम्। अतः शक्यतावच्छेदकभेदेन शक्ये यः आश्रयः सोऽपि भिन्नः। अतः फलाश्रयः इत्यत्र यः आश्रयः तत्र आश्रयत्वं व्यापाराश्रयगत यदाश्रयत्वं तस्मात् भिन्नं तद्भेदेन तत्र आश्रयः तत्र भिन्नः। अत्रापि आश्रयत्वं भिन्नं। आश्रयत्वं कथं भिन्नं? निरूपकस्य भेदात्। अतः अत्रत्यः आश्रयः तदाश्रयापेक्षया भिन्नः। अतएव नागेशः कौण्डभट्टः कथयति शक्यतावच्छेदकी भूतं यदाश्रयत्वं तच्च तच्छक्तिविशेषरूपम् अखण्डोपाधि धर्मस्वरूपं स्वरूपेण भासमान धर्मविशेषरूपम् इति सुवर्त्यनिर्णये अस्माभिः वक्ष्यते प्रतिपादयिष्यते। एतावता इदानीं सिद्धमस्ति। धातुवाच्यं फलं व्यापारश्च धातुवाच्यः।
फल व्यापारयोः धातुवाच्यत्वं धातोः फल व्यापारवाचकत्वम् इत्यस्माभिः उररीकृतम्। तर्हि फल व्यापारयोः धातुवाच्यत्वं स्वीकृत्य आश्रयस्य आख्यातवाच्यत्वं च अङ्गीकृतं सिद्धान्तितम्। आश्रयः आख्यातवाच्यः, तर्हि आख्यातस्य आश्रयस्य आख्यातवाच्यत्वं फलव्यापारयोः धातुवाच्यत्वम् एतत् सर्वं महता समारम्भेण इदानीं सिद्धान्तितं कौण्डभट्टेन स्वीयं सिद्धान्तम् उपस्थापितवान्। कौण्डभट्टः सर्वप्रथमम् आदौ शाब्दिकसिद्धान्तान् उपस्थापितवान्। शाब्दिकानां ये सिद्धान्ताः फलव्यापारयोर्धातुवाच्यत्वम् इति अवश्यमभ्युपेयम्, एवञ्च आश्रयस्य आख्यातवाच्यत्वम् अवश्यम् अङ्गीकार्यम्। एतत् सर्वं प्रतिपाद्य निरूप्य च नागे कौण्डभट्टः इदानीं प्रश्नम् उपस्थापयितुम् इच्छति। यतो हि शाब्दिक सिद्धांत भिन्ना, शाब्दिक सिद्धांत अपोषका, शाब्दिक सिद्धांत विरुद्धा जे सिद्धांताः नैयायिकानां मीमांसकानां च सन्ति, तान् सिद्धांतान् सर्वथा प्रखण्डयितुम् इच्छति अयं कौण्डभट्टः। अतएव इदानीं स्वीयं सिद्धान्तं सर्वथा निरूप्य अत्र किमपि जिज्ञास्यं किमप्यपूर्वं प्रश्नतत्त्वम् उपस्थापयति। सः कथयति ननु इति। ननु शब्देन प्रश्नम् उपस्थापयति। प्रश्नः कः? प्रश्नः अयमस्ति यत् भवद्भिः शाब्दिकैः स्वयमेव प्रतिज्ञातं यत् फलाश्रयः व्यापाराश्रयः। फलाश्रयः इत्यस्य अर्थः कर्म इति, व्यापाराश्रयः इत्यस्य अर्थः कर्ता। तर्हि कर्ता आख्यातस्य अर्थः, कर्म इति आख्यातस्य अर्थः। तस्मात् तिङर्थः कर्ता तिङर्थश्च कर्म इति शाब्दिकैः अङ्गीक्रियते। तदुपरि नैयायिकानां मीमांसकानां प्रश्नः। आदौ मीमांसकाः आक्षिपन्ति, मीमांसकाः इदानीं प्रश्नम् उपस्थापयन्ति। तादृशान् मीमांसकान् खण्डयितुम् इदानीं कौण्डभट्टः प्रवर्तते इति। मीमांसकः कथयति अनयोः कर्तृकर्मणोः आख्यातवाच्यत्वे किं मानम्? आख्यातवाच्यः कर्ता, आख्यातवाच्यः वाच्यं कर्म, तर्हि कर्तृकर्मणोः आख्यातार्थत्वे आख्यातवाच्यत्वे किं मानम् इति मीमांसकानां प्रश्नः। मीमांसकाः प्रश्नम् उपस्थापयन्ति यत् कर्तृकर्मणोः आख्यातवाच्यत्वमिति अभ्युपेते, तत्र प्रमाणं किमस्ति? केन प्रमाणेन आख्यातवाच्यः कर्ता आख्यातवाच्यञ्च कर्म शाब्दिकैः स्वीक्रियते इति मीमांसकानां प्रथमः आक्षेपः। कौण्डभट्टः उत्तरं ददाति। मीमांसकानां यः प्रश्नः, तं प्रश्नम् इदानीम् अनूद्य उत्तरं ददाति। यदि अहं प्रक्षामि मीमांसकानां मते आख्यातवाच्यं किम्, तदा भवद्भिः यथाशीघ्रं वक्तव्यं मीमांसकैः भावनायाः आख्यातवाच्यत्वम् अङ्गीक्रियते। मीमांसक मते भावना आख्यातवाच्य, किन्तु अस्माकं मते भावना आख्यातवाच्या नास्ति, भावना धातुवाच्या। अस्माकं मते कर्ता आख्यातवाच्यः, तेषां मते मीमांसकानां मते कर्तुः आक्षेपात् बोधः। आश्रयस्य आक्षेप द्वारा बोधो भविष्यति। यतो हि भावना क्वचित् आश्रिता, निराश्रिता भावना अनुपपन्ना, आश्रयं विना भावना अनुपपन्ना, येन विना यद् अनुपपद्यते तेन उपपादनार्थं तस्य आक्षेपः। तर्हि आश्रयस्य आक्षेपः।
तर्हि आक्षेपद्वारा आश्रयस्य बोध संभवा तस्मात् फलं मात्रं धात्वर्थः भावना आख्यातवाच्या कथम आख्यातवाच्य कर्ता आख्यातवाच्यंच कर्मिति मीम शाब्दकैः कथम अभ्युपेते इति मीमांसकानां प्रश्नः। यद्यहं प्रक्षामि मीमांसकाः प्रष्टव्याः यत् भावना आख्यातवाच्या भवद्भिः अंगीक्रियते। भावनायाः आख्यातवाच्यत्व स्वीकारे का वाचो युक्तिः? किमर्थं भावनायाः आख्यातवाच्यत्वं? तदा इयं वाचो युक्तिः यदि आख्यातवाच्या भावना न स्यात् तदा तस्याः प्राधान्यं न स्यात्। प्रधानः स एव अर्थः भवति यः अर्थः प्रत्ययेन वाच्यः, स एव अर्थः प्राधान्यं लभते, स एव अर्थः प्रधानो भवति यः अर्थः प्रत्ययवाच्यः। यदि भावना तिङ् प्रत्ययवाच्या नास्ति आख्यातवाच्या नास्ति प्रत्ययवाच्यत्वं भावनायाः नास्ति तदा प्रकृति प्रत्यार्थ्यो सहार्थं ब्रूतः प्रत्यार्थस्य प्राधान्यमिति सिद्धान्तानुरोधेन भावनायाः प्राधान्यं न स्यात्। अतः भावना शाब्दबोधे प्राधान्यं प्राप्नोति। अतः भावनायाः प्रत्ययवाच्यत्वम् आख्यातवाच्यत्वम् अवश्यम् अभ्युपेयम् इति मीमांसकानां केषाञ्चित् मीमांसकानाम् अयं सिद्धान्तः। तादृशं सिद्धान्तं स्वीकृत्य कौण्डभट्टः इदानीं खण्डयितुं प्रवर्तते। सर्वप्रथमं मीमांसकैः आक्षिप्यते। मीमांसकाः प्रश्नम् उपस्थापयन्ति। ते कथयन्ति कर्ता आख्यातवाच्यः कर्म च आख्यातवाच्यमत्र का वाचो युक्तिः किं प्रमाणमिति प्रथमः प्रश्नः। तदानीं तत् प्रश्नं श्रुत्वा नागे कौण्डभट्टः कथयति प्रतीतेः प्रामाण्यं प्रतीतिस्तावत् प्रमाणीभूता वर्तते। प्रतीत्या च अस्माभिः कर्ता आख्यातवाच्यः कर्म च आख्यातवाच्यमिति अंगीक्रियते। प्रतीतेः तर्हि प्रतीतिः कीदृशी वर्तते? प्रतीतिः एतादृशी यत् देवदत्ता भिन्न आश्रयः तद् वृत्तिः पाकानुकूल व्यापारः। तत्र आश्रयस्य प्रतीतिः प्रथमान्तार्थस्य आख्यातवाच्य व्यापाराश्रयेण साकम् आश्रयेण साकं प्रथमान्तार्थस्य भेदान्वयः तदा देवदत्ता भिन्नः यः आश्रयः तद्वृत्तिः वर्तमानकालिकः पाकानुकूल व्यापारः इति प्रतीतौ आश्रयः भासते। देवदत्तः पचतीति वाक्यजन्य शाब्दबोधे आश्रयस्य प्रतीतिः अस्माभिः दृश्यते। अस्माकीना प्रतीतिः इयम्। एतस्यां प्रतीतौ आश्रयः भासते। यदि आश्रयः आख्यातस्य अर्थः न स्यात् तदा आख्यातार्थकर्त्रा सह प्रथमान्तार्थस्य अभेदान्वयः अनुपपन्नः स्यात्। अतः सामानाधिकरण्यानुरोधेन अवश्यम् आश्रयस्य आख्यातवाच्यत्वम् अस्माभिः अंगीकार्यम्। तस्मात् प्रतीतिः प्रमाणं वर्तते। कं प्रति? कर्ता आख्यातस्य अर्थः कर्म च आख्यातस्य अर्थः अत्र प्रतीतिः तावत् प्रमाणभूता अस्ति। तत्र पुनः मीमांसकः आक्षिपति यदि प्रतीतिः प्रमाणं वर्तते देवदत्ता भिन्न आश्रयवृत्तिः पाकानुकूल व्यापारः एवं भूता या प्रतीतिः सा प्रतीतिः आश्रय रूपे आख्यातवाच्ये प्रमाणं वर्तते चेत् तदा प्रतीतिस्तु अन्यथैतुं शक्यते। अन्यथैव प्रतीतेः प्रतिपादनं कर्तुं शक्यते। तस्मात् प्रतीतिः प्रमाणं नास्ति। कथम् अन्यथैतुं शक्यते? तदा कौण्डभट्ट मीमांसकः कथयति
प्रतीतिस्तु अन्यथा सिद्धा प्रतीते ही अन्यथैतुं शक्यते या प्रतीति ही आश्रयस्य यत्र भवति सा प्रतीति ही लक्षणया भविष्यति। लक्षण आश्रयस्य प्रतीति ही लक्षणया भविष्यति। कस्य कुत्र लक्षण कस्मिन् अर्थे लक्षण मीमांसकाः प्रष्टव्याः। तदा आख्यातस्य भावनायां शक्ति मीमांसक मते आश्रय च लक्षण इति वदन्ति मीमांसका। भावनायाः आख्यातवाच्यत्वं शक्त्या आश्रयस्य लक्ष्यत्वं लक्षणया। किंतु यदि भावनायां शक्तौ आश्रये च लक्षणा अस्माभिः मीमांसकमतानुसारं स्वीक्रियते तदा युगपद वृत्तिद्वय विरोधः। असति तात्पर्ये युगपद वृत्तिद्वयं न स्वीकार्यं। भावना रूपस्य अर्थस्य बोधाय आख्याते शक्तिः आश्रय रूपस्य अर्थस्य बोधाय आख्याते लक्षणा। तर्हि युगपद एक कालावच्छेदेन अर्थद्वयं बोधयितुं वृत्तिद्वयं नैव अभ्युपेयं यतो हि युगपद वृत्तिद्वय विरोधः। अतः न तावद् आश्रयस्य प्रतीतिः लक्षणया भवितुमर्हति। यदुच्यते मास्तु आश्रय लक्षण आख्यातस्य भावना विशिष्टे आश्रय लक्षण। यदि भावना विशिष्टे आश्रय लक्षणा क्रियते तदा भावनायाः प्राधान्यं न स्यात्। प्राधान्यं तु आश्रयस्य स्यात्। अतः प्रथमान्तार्थ प्राधान्यम् आगच्छेत् भावनायाः प्राधान्यं नागच्छेत्। अभी तो भवद्भिः मीमांसकैः अंगीक्रियते भावना प्रधानम् आख्यातमिति भवद्भिरङ्गीक्रियते। तर्हि भवतां मतं सर्वथा विपरीतं विरुद्धं च स्यात्। अतः न भावनायां शक्तौ आश्रय लक्षणा युगपद वृत्तिद्वय विरोधः न वा भावना विशिष्टे आश्रय लक्षणा भावनायाः प्राधान्यानुपपत्तिः। प्राधान्यं न स्यात् प्रतिज्ञा भंग विरोधः प्रतिज्ञायाः भंगापत्तिः। तस्मात् लक्षणया प्रतीतेः ग्रहणं कर्तुं न शक्यं केनापि। या प्रतीतिः आश्रय विषयिणी भवति तस्याः प्रतीतेः उपपादनं लक्षणया न केनापि कर्तुं शक्यते। तदा मीमांसकः कथयति आक्षेपात् प्रतीतिः कर्तव्या। आक्षेपात् प्रभाकरः आक्षेपवादिनः मीमांसकाः ते कथयन्ति या प्रतीतिः श्रीमद्भिः क्रियते आश्रयस्य सा प्रतीतिः न लक्षणया चेत् तदा आक्षेपात् भविष्यति। कथम् आक्षेपः? भावना आख्यातवाच्या किंतु सा भावना आश्रयं विना अनुपपन्ना। कथम? भावना अवश्यं यदि किंचित आश्रिता भवति निराश्रिता भावना न भवति। भावना क्वचित् तिष्ठत्येव। अतः आश्रयं विना भावना अनुपपन्ना तस्मात् तद उपपादनार्थम आश्रयस्य आक्षेपः। तर्हि शाब्दबोधे आश्रयस्य प्रतीतिः आक्षेपात् भविष्यति। तस्मात् प्रतीतेः प्रामाण्यं नास्ति यतो हि प्रतीतिस्तु लक्षणया भविष्यति आक्षेपात् भविष्यति प्रथमान्त पदात् वा भविष्यति। आश्रयस्य प्रतीतिः प्रथम देवदत्तः ओदनं पचति। एतस्मिन् वाक्ये आश्रयस्य प्रतीतिः देवदत्त प्रथमान्त पदेनैव भविष्यति। प्रथमान्त पदोपस्थापितः अर्थः अपि आश्रयः। तर्हि आश्रयस्य प्रतीतिः प्रथमान्त पदात् प्रथमान्तात् आक्षेपात् लक्षणया वा आश्रयस्य प्रतीतेः संभवात्। कथम आश्रय रूपः अर्थः आख्यातस्य तिङर्थस्य तिङः आश्रय रूपः अर्थः आख्यातस्य तिङः वा कथम स्वीक्रियते इति मीमांसकानां प्रश्नः। अयमस्ति प्रश्नः मीमांसकानां। तस्मात् नास्ति आख्यात आश्रये तो तिङस्मृताः तिङ पदम् आश्रये सक्तमिति वक्तुम् अशक्यम्। नास्ति तिङ पदस्य अर्थः आश्रयः इति। अतः मीमांसकानामस्ति अयं प्रश्नः आश्रयः तिङ पदस्य अर्थः नास्ति। आश्रयः
प्रतीतेः लक्षणया आक्षेपात्वा बोधयितुं शक्यः इति चेत् तदा कौण्डभट्टः कथयति अत्रोच्यते अस्माभिः सत्यं श्रीमद्भिः प्रतिपादितम् आश्रयस्य प्रतीतिः लक्षणया आक्षेपात् प्रथमान्तपदाद् वा भवितुमर्हति इति सत्यं किन्तु इदानीं यदि आश्रयः आख्यातस्य तिङः अर्थः नाङ्गीक्रियते तदा अनुशासनविरोधः न केनापि सह्यते न सौढव्यः अनुशासनविरोधः अतः अनुशासनविरोधम् उपपादयति अनुशासनम् इदानीं विरुणद्धि कथम अनुशासनविरोधः किन्नाम अनुशासनं यस्य विरोधः मीमांसकमते भवति लह कर्मणि च भावे चाकर्मकेभ्यः इदम् अनुशासनम् लह कर्मणि च भावे चाकर्मकेभ्यः अत्र सूत्रे चकारात् लह कर्मणि चैति चकारात् कर्तरि कृत इति सूत्रात् कर्तरि इति अनुकृष्यते यदि कर्तरि इत्यस्य अनुवृत्तिः अनुकर्षणं चकारात् तदा लह कर्मणि च भावे चाकर्मकेभ्यः शकर्मकेभ्यः धातुभ्यः लकारः कर्मणि कर्तरि अकर्मकेभ्यः धातुभ्यः लकारः भावे यस्मिन्नर्थे यः लकारः तस्य लकारस्य स एव अर्थः यदि लकारः कर्मणि कर्तरि तदा लकारस्य लकारस्थानिकस्य तिङः कर्मणि कर्मकर्ता च अर्थः अतः यदि कर्मकर्ता तिङ् पदस्य अर्थः न स्यात् तदा कथम एतस्य सूत्रस्य एतावती वृत्तिः स्यात् लकाराः सकर्मकेभ्यः कर्मणि कर्तरि यतो हि लकार स्थानिकः तिङ् आस्थान्यर्थाभिधान तिङर्थस्यैव आदेशः नव्याः प्राचीनास्तु आदेशेषु शक्तिः आदेशे यः अर्थः लोकात् प्राप्तः सः अर्थः स्थानिनि आरोप्य स्थानीनां वाचकत्वम् अंगीक्रियते इति प्राचीना किंतु इदानीं यदि आख्यातस्य अर्थः आश्रयः अंगीक्रियते तदा महान् दोषः यः मीमांसकैः दत्तः तेषां मीमांसकानां मतं निराकृत्य अनुशासन विरोधं ददाति कौण्डभट्टः तस्मात् अनुशासन विरोधः कथमस्ति एतत् सर्वम् इदानीं मया किञ्चित् प्रतिपादितं पुनश्च अग्रिमे सप्ताहे यतो हि सप्ताहे दिनत्रयम् एव निश्चितम् अस्ति पुनः अग्रिमे सप्ताहे सोमवासरे अनुशासन विरोधः मीमांसकानां मते कथमागच्छति यतो हि मीमांसकाः भावनायाः आख्यातवाच्यत्वम् अङ्गीकुर्वन्ति शाब्दिकाः कर्तुः कर्मणश्च आख्यातवाच्यत्वमिति कुर्वन्ति तर्हि शाब्दिकानां मतं समीचीनं मीमांसकानां मतं समीचीनम् एतत् सर्वम् औचित्यानौचित्य विवेकं करिष्यामः अग्रिमे सप्ताहे राधा विलेन्नेर्मान् मां पश्यति अहं सूचयितुम् इच्छामि भवतामपि कश्चन समयः भवत्यां कश्चन समयः अस्ति वार्ता करणीया तदनुसारं तुभ्यमपि अहं समयं प्रदास्यामि एतावदेव उक्त्वा अहम् अत्रैव विरमामि सायंकालः इदानीं सम्पन्नः 7:00 अग्रिमे सप्ताहे अनुशासन विरोधः कथं भवति मीमांसकानां सिद्धान्ते मीमांसक मते ननु अनयोः आख्यातार्थत्वे किं मानं कर्तुकर्मणोः आख्यातवाच्यत्वं कर्ता आख्यातवाच्यः कर्म च आख्यातवाच्यम् एतस्मिन् सन्दर्भे मीमांसकानां यः प्रश्नः तस्य प्रश्नस्य उद्भावना मया कृता उत्तरं तत्र अग्रिमे सप्ताहे भविष्यति कथं लः कर्मणि च भावे चाकर्मकेभ्यः एतस्य अनुशासनस्य विरोधः चकारात् किं गृह्यते
तुल्य योगक्षेमं कथमागच्छति एतत् सर्वम् अहं वैशद्येन निरूपणं करिष्यामि। एतावदेव उक्त्वा विरमामि। सर्वेभ्यः धन्यवादं प्रयच्छामि। छात्रेभ्यः आशीर्वचांसि मया प्रदीयन्ते। उत्तरोत्तरं सर्वे छात्राः वर्धन्ताम्। एतावदेव उक्त्वा भगवन्तं विश्वनाथं प्रणम्य अहम् अत्रैव विरमामि। धन्यवादार्हा।